பூமாதேவி என்பர்கள் அனைவருக்கும் வணக்கம் இந்த நாளும் இனி வரப்போகும் நாட்களும் அனைவருக்கும் இனிமையானதாக அமைய வாழ்த்துக்கள் நாம் இன்று மகாலயபட்ச திவிதியையில் வணங்க வேண்டிய தேவிகளான உமா கௌரி அன்னபூர்ணாவின் மந்திரங்கள் ஸ்லோகங்கள் நாமாவளியினை பாராயணம் போகிறோம் மந்திரம் ஓம் ஹ்ரீம் கௌரியை நமஹா உமாதேவி ஸ்லோகம் उमामहेश्वरी जगन्माता पार्वती परमेश्वरी त्र्यम्बके त्रिलोकेशि नमस्तेस्तु जगत्प्रिये अन्नपूर्णेश्वरि स्तोत्रम् अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती पार्वतीं श्रीमङ्गलगौरीस्तोत्रं देवी द्वदीयचरणाम्बुजरेणुगौरीम् बालत्तलीं वहदि यप्रनदी प्रवीणः जन्मान्तरे वीरजनीकरचारुणिका तां गौरयत्यतितरां किल तस्य पुंसः श्रीमङ्गले सकलमङ्गलजन्मभूमि श्रीमङ्गले सकलकल्मषतूलवह्ने श्रीमङ्गले सकलदानवतर्पहन्त्री श्रीमङ्गले किलमिदम् परिपाहि विश्वम् विश्वेश्वरी त्वमसि विश्वजनस्य कर्त्री त्वं पालयित्रयसी तथा प्रलयेऽपि हन्त्री त्वं नाम कीर्तनसमुल्लसदच्च पुण्या श्रोतस्विनी हरति पातकूलवृक्षान् मातर्भवाणि भवति भवतीव्रदुःखसंभारहारिणि भवती भवती शरण्यमिहास्ति नान्या धन्यात एव भुवनेषु तव एव ये मान्या येषु स्फुरे तव कटाक्षः ये त्वा स्मरन्ति सततं सहजप्रकाशां काशीपुरस्थितिमतीं न तमोक्षलक्ष्मीं तां संस्मरेत्समरहरो धृदशुग्धबुद्धिं निर्वाणरक्षणविचक्षण पात्रभूतान् मातस्तवाङ्घ्रियुगलं विमलं हृदिस्तं यस्यास्ति तस्य भुवनं सकलं करस्तं यो नामदे जयेति मङ्गलगौरी नित्यं सिद्ध्यष्टकं न परिमुञ्चति तस्य गेहम् त्वं देवि वेदजननी प्रणवस्वरूपा गायत्र्यसि त्वमसि वै द्विजकामधेनुः त्वं व्याहृतित्रयमिका किल कर्मसिद्ध्यै स्वाहा स्वदातिषुमनक् पितृप्तिहेतुः गौरी त्वमेव शसि मौलिनि वेदसि त्वं सावित्र्यसि त्वमसि चक्रिणी चारुलक्ष्मीः कास्यां त्वमस्य मलरूपिणी मोक्षलक्ष्मि त्वं मे शरण्यमिह मङ्गलगौरी माता सुद्वेतितां स्मरहार्दशरीरशोभां श्रीमङ्गलाष्टकमः तवनेन भानुः देवीं च देवमसक् कृत्परितक्प्रणम्यदूष्णीं बभूव सविता शिवयोक्पुरस्तात् मङ्गलगौरीनामावली ॐ गौर्यै नमः ॐ गणेशजनन्यै नमः ॐ गिरिराजतनुद्भवायै नमः ॐ गुहाम्बिकायै नमः ॐ जगन्मातृ नमः ॐ गङ्गाधरकुटुम्बिन्यै नमः ॐ वीरभद्रप्रसुवे नमः ॐ विश्ववव्यापिन्यै नमः ॐ विश्वरूपिण्यै नमः ॐ अष्टमूर्त्यात्मिकाय नमः ॐ कष्टदारित्र्यसमन्यै नमः ॐ शिवायै नमः ॐ साम्भव्यै नमः ॐ साकर्यै नमः ॐ बालायै नमः ॐ भवान्यै नमः ॐ भद्रदायिन्यै नमः ॐ माङ्गल्यदायिन्यै नमः ஓம் மாா நம மஞ்சுபாஷி நம மகேஸ்வியை நம நைவேம் प्राणाय स्वाहा ॐ अबानाय स्वाहा ॐ व्यानाय स्वाहा ॐ मुदानाय स्वाहा ॐ समानाय स्वाहा प्राणपानव्यानोतानसमानाय नमः अन्नं नैवेद्यं समर्पयामि आरति ॐ ज्योतिर्मयी जय जय गौरीमाता जय जय உமாமேரி ஜ அன்னப்பூர்ணேரி ஜய ஜய நமஸ நமஸம் நமஸேஸ் மகாமாயிணி சிவை பிரியமாத்தை பார்த்தை நமோ நம